नमस्सर्वेभ्यः। इदानीम् अहं बहु सन्तोषेण एकं विषयं वदामि। मम एकः छात्रः अस्ति वरुण् भारद्वाज इति। सः प्रारम्भकक्षां समापितवान्, प्रगतिकक्षां समापितवान्। इदानीं प्रयोगः नाम अस्माकम् एकः संस्कृतप्रयोगशाला अस्ति, यत्र वयम् अस्माकं संस्कृतज्ञानस्य उपयोगं कुर्मः। किमपि काव्यं स्वीकृत्य पठामः, स्तोत्रं स्वीकृत्य तस्य अर्थस्य विश्लेषणं कुर्मः, कथापुस्तकम् एकं लिखितवन्तः स्मः। एवम् अस्ति। तस्मिन् वर्गे अपि वरुण् महोदयः अस्ति। इदानीम् आषाढमासे वरुण् महोदयः एकां स्पर्धाम् आयोजितवान् अस्ति। कल्पनात्मकं लेखनीयम् अस्ति। तदर्थं सः पुरस्कारधनमपि ददाति। स्पर्धायाः विवरणं वरुण् महोदयः स्वयं ददाति। सः मां पृष्टवान्, सर्वेषां लेखनानि भवती पठित्वा कः विजेता इति निर्णेतुं शक्नोति वा इति। किन्तु मम कृते इदानीं तावान् समयः नास्ति, अतः अहं निर्णायिका नास्मि, अन्यः एकः महोदयः निर्णायकः अस्ति। ये संस्कृतं जानन्ति कृपया एतस्यां स्पर्धायां भागं वहन्तु। सम्यक् भवति, कल्पनात्मकं लेखनं लिखितुं सम्यक् भवति। संस्कृतं लिखितुम् एकः उत्तमः अवसरः अपि। जयं प्राप्नुवन्ति वा न वा, परन्तु लेखनं क्रियते चेत् तस्मिन् महान् आनन्दः प्राप्यते। अतः ये संस्कृतं जानन्ति, बहु न जानन्ति चेदपि, किञ्चित् जानन्ति चेदपि, यावत् संस्कृतं जानन्ति तस्य उपयोगं, तस्य ज्ञानस्य उपयोगं कृत्वा वाक्यानि रचयन्तु, अस्यां स्पर्धायां भागं वहन्तु। इदानीं वरुण् महोदयः स्वयं वदति स्पर्धायाः विवरणं। नमो नमः। अग्रे किं भविष्यति नाम आषाढमासस्य स्पर्धा अस्ति, अधुना प्रचलन् अस्ति। स्वकथां सम्यक् खलु @gmail.com वैपत्रसङ्केतं प्रति समर्पयतु। स्पर्धा 1948 आषाढशुक्लपक्षप्रतिपद आरभ्य श्रवणमासस्य शुक्लपक्षप्रतिपदपर्यन्तं निरवशेषेण एकमासं प्रचलति। अर्थात् स्पर्धा 13 ऑगस्ट पर्यन्तं प्रचलति। स्पर्धायां किं करणीयम्? अधुना अहं किञ्चित् सूचना ददामि। तस्य आधारित कथा रचनीयम्। दक्षिणाभिमुख्यां भित्तौ एकं सूक्ष्माकारं चित्रमस्ति। देयर इज ए स्मॉल पेंटिंग इन द सदर्न वॉल। तस्य एकं रहस्यमस्ति। It has a secret. यदि त्वम् अर्धनिशायां रहस्यभेद इति त्रिवारम् उच्चैः वदसि चेत् त्वं चित्रलोकं प्रवेष्टुं शक्नोषि। If you at the middle of the night say रहस्यभेद 3 times, then you can enter the picture world. चित्रलोकस्य नद्याः उत्तरणं कर्तुं नाविकस्य साहाय्यम् आवश्यकम्। In order to navigate the river in the painting, you need the help of the boatman. Parantu navikaya 5 रूप्यकाणि दातुं मा विस्मर. But don't forget to pay 5 rupees to the boatman. अधुना मध्यरात्रः अस्ति. It is now midnight. त्वं त्रिवारं रहस्यभेद इति आक्रोशसि. You yell thrice रहस्यभेद. अग्रे किं भविष्यति? न्यूनातिन्यूनं 20 वाक्यानि लिखित्वा कथां रचयतु। What happens next? स्पर्धाजेयं धनमपि अस्ति। There is prize money to be won. प्रथमपदं 3600 rupees अथवा तस्य मूल्यस्य कृते चौखम्बा पुस्तकापणात् इष्टग्रन्थाः। So you can either order books from the Chaukhamba bookstore for that value, or you will earn in cash money prize. Dvitiya padam 2600 rupees, or same books of that value. Tritiya padam 1600 rupees. Competition is ongoing and looking forward to all your submissions. The judge for this particular competition is Shriman Gadi Manojah, Bengaluru Nivasi,
दिव्यवाणी संस्कृतम् इति संस्थाचालकः, संस्कृतभाषाप्रियः, ईश्वरभक्तः, स्वाध्यायशीलः, games.sanskrit.dev इति संस्कृतक्रीडाजालस्थानस्य निर्माता, अध्यापने रतः, संस्कृतभाषापोषणाय कटिबद्धश्च. So your submissions to the email ID samyakkhalu@gmail.com will be evaluated by Shri Manoj Gadi Prakash. धन्यवाद. सर्वैः अवगतं खलु. एका भित्तिः अस्ति, रात्रौ तस्य पुरतः स्थित्वा रहस्यभेद इति त्रिवारम् उच्यते चेत् भित्तिः उद्घाटिता भवति, तस्मात् अन्यः लोकः एव उद्घाटितः भवति. कीदृशः लोकः उद्घाटितः भवते इति लिखन्तु. कृपया लेखनानि मम कृते मा प्रेषयन्तु. इदानीं बहूनि विद्युत्पत्राणि मम कृते आगच्छन्ति, अतः एतदपि मा प्रेषयन्तु. सम्यक् खलु @gmail.com तदस्ति वरुण् महोदयस्य सङ्केतः. तत्र प्रेषयन्तु. तत्त्वं कृते मा प्रेषयन्तु. सर्वेषामपि शुभं भूयात्. सर्वेपि लिखन्तु. यद्यपि सर्वे जयं प्राप्तुं न शक्नुवन्ति, तथापि सर्वे लेखनं तु लिखित्वा आनन्दं प्राप्नुवन्तु इति मम आशा.